हरि ओम। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिहृद्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। ॐ नमो भगवते श्रीवासुदेवाय। ॐ नमः शिवाय। ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतभृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययपुरुषस्वाते क्षेत्रज्ञोऽक्षर एव च योगो योगविदान्नीता प्रधानपुरुषेश्वरः नारसिंह वपुः श्रीमान् केशव पुरुषोत्तमः सर्वशर्व शिवस्थाणुर्भूतादिर्निरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयम्भू शम्भुरादित्य पुष्कराक्षो महासुनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभो मरप्रभु विश्वकर्मा मनुस्त्वष्टा स्थविष्ठस्थविरो ध्रुवः अग्राह्यः लोहिताक्ष प्रदनः प्रभूतश्रीककुब्धाम पवित्रमङ्गलं परम् ईशान प्राणद प्राणो ज्येष्ठ श्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुराधर्ष कृतज्ञ कृतिरात्मवान् सुरेश शरणं शर्म विश्वगीता प्रजाभवः अहस्संवत्सरो व्याल प्रत्ययः सर्वदर्शनः अजः सर्वेश्वर सिद्ध सिद्धि सर्वाधिरक्षितः वृषाकपिलमेयात्मा सर्वयोगविनिसृतः वसुर्वसुमना सत्य समात्मा संहितः समः अमोघ पुण्डरीकाक्षो ऋषकर्मा ऋषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनि शुचिश्रवाः अमृतशाश्वतस्थाणुर्वरारोहो महातपाः सर्वः विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्ष सुराध्यक्षो धर्माध्यक्ष कृताकृतः चतुरात्मा चतुर्व्यूह चतुर्दंश चतुर्भुजः राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादियः अनघो विजयो जेता विश्वयोनि पुनर्वसुः उपेन्द्रो वामनप्रांशुरमोघशुचिर्विदः अतीन्द्रसङ्ग्रह सर्गो धृतात्मा नियमो यमः वेद्यो वैद्य सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देशवपुः श्रीमानमेयात्मा महादृग महेश्वासो महीभर्ता श्रीनिवाससुताङ्गतिः अनिरुद्धसुरानन्दो गोविन्दो गोविदाम्बतिः मरीचिर्दमनोहंस सुपर्णो भुजगोत्तमः हिरण्यावश्रुतवा पद्मनाभ प्रजापतिः अमृतः सर्वदक्षिणः सन्धाता सन्धिमान् शिरः अजो दुर्मर्शनः विश्रुतात्मा सुरार्यः गुरुर्गुरुतमो धाम सत्यसत्यपराक्रमः निमिषो निमिषस्रग्रीवाचस्पतिर्दारवीः अग्रणीर्गामणि श्रीमान् न्यायो नीता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपाद आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः अहसंवर्तको वह्निरनिलो धरणीधरः सुप्रसादप्रसन्नात्मा विश्वधृग्विश्वभुग्विभुः सत्कर्ता सत्कृतस्वाधुर्यनुर्नारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्टशिष्टऋषिः सिद्धार्थसिद्धसङ्कल्प सिद्धिदसिद्धिसाधनः वृषाहि वृषभो विष्णुर्ऋषिपर्वार्षोदरः वर्धनो वर्धमानश्च विविक्तस्मृतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुरो वसुः नैकरूपो बृहद्रूपशितिविष्टप्रकाशनः ओजस्तेजो जिग्रः प्रकाशात्मा प्रतापनः रुद्रस्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः। अमृतांशुर्भवो भानुशरविन्दुसुरेश्वरः औषधं जगदस्ते तु सत्यधर्मपराक्रमः भूतभव्यभवन्नाथ पवन पावनो कामः कामकृत्कान्त काम कामप्रदप्रभुः युगादिवृद्धिकावर्तो नैकमायो महाशनः अदृश्यव्यक्तरूपश्च सहस्रयुगनन्दयित इष्टो विशिष्टशिष्टेष्ट शिखण्डी नमुषोरुषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतप्रथितप्राण प्राणदो वासुवार्यः अपामितिष्ठानमप्रमत्तप्रतिष्ठितः स्कन्दस्कन्दधरो धूयो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेव पुरन्द्रः अशोकस्तारणस्तारशूरशौर्यजनेश्वरः अनुकूलशतावर्त पद्मी पद्मनिवेक्षणः पद्मनाभोरविन्दाक्ष पद्मगर्भशरीरहृद महर्दिरुद्धो रुद्धात्मा महाक्षो गरुडध्वजः अतुलशरभो भीमसमयज्ञो हरे हरे सर्वलक्षणलक्षण्यो लक्ष्मीवान् मितिञ्जयः वीक्षरो रोहितो मार्गो हेतुर्दामोदरस्वः महीधरो महाभागो वेगवान् मिताशनः उद्भवक्षोभनो देव श्रीगर्भ परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो ध्रुवः व्यवसायो व्यवस्थान संस्थान स्थानो ध्रुवः परभि परमस्पष्ट तुष्ट पुष्ट शुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठ पुरुष प्राण प्राण प्रणवकृतः हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुदोक्षः ऋतुसुदर्शनकाल परमेशी परिजः उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थानुप्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णस्थविष्टो भूर्धर्मयूपो महामकः नक्षत्राणि नक्षत्रे क्षमक्षामसमीहनः यज्ञैज्यो महेशश्च ऋतुसत्रं सुताङ्ग्रे सर्वदर्शि विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुहृदसुमुखसूक्ष्म सुघोष मनोहरो जितक्रोधो वीरबाहुर्दारुणः स्वापनसोषो व्यापी नैकात्मा नैककर्मकृत वत्सलो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मकृद्धर्मकृद्धर्मी सदक्षरमक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गभस्तिनी सत्त्वस्थ सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरोपतिर्गोप्ता ज्ञानगम्यपुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपोऽमृतवः सोम पुरुदत्तमः विनयोदय सत्यसन्धो दाशारसात्वताम्बरे जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्भोनिरनन्तात्मा महोदधिशयोऽन्तकः अजोमराज स्वाभाव्यो जितामित्रप्रमोदनः आनन्दोऽनन्दनो नन्द सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो वीरिणीपतिः श्रीपदश्रीदशाध्यक्षो महाशृङ्गकृतान्तर्गत महावराहो गोविन्द सुषेण कनकाङ्गने गुह्यो गभीरो गहनो गुप्तश्च मेघाश्वाङ्गो जितकृष्णो दृढसङ्कर्षणोच्युतः वरुणो वारुणो वृक्ष पुष्कराक्षो महामनाः भगवान् भगवानन्दी वनमाली हराजः आदित्यो ज्योतिरादित्य सहिष्णुर्गजत्तमः सुधन्वाखण्डपरशुर्दारुणो द्रविणप्रदः दिवसृक्सर्वद्रव्यासो वाचस्पतिर्योग्यः त्रिसामस्वामरस्वाम निर्वाणं देशलं विजय सन्न्यासकृक्षमशान्तो निष्ठा शान्तिपरायणम् शिवाङ्गशान्तिरस्रष्टा कुमुदकुबलीशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्त्य निवृत्तात्मा संक्षेप्ता क्षेमकृशिवः श्रीवत्सवक्षा श्रीवास श्रीवै श्रीमताम्बरः श्रीर श्रीश श्रीनिवास श्रीनिधि श्रीभावनः श्रीधर श्रीकर श्रेय श्रीमालोकत्रयाश्रयः स्वक्षस्वङ्गशतानन्दो नन्दिर्ज्योतिर्गणेश्वरः। विजितात्मा विधेयात्मा सत्कीर्तिश्छिन्नसंशयः उदीर्ण सर्वदश्चक्षुगणीशशाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकशोकनाशनः अर्चिष्मानच्युतकुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो गतिरथ प्रद्युम्नो मितविक्रमः कालनेमिनिहावीरशौरीषु गजनीश्वरः त्रिलोकात्मा त्रिलोकेश केशव केशिहा हरि कामदेव कामपाल कामी कान्तृतागमः अनिर्देशो पूर्विष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्म तद्ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तवप्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णपूरयिता पुण्यपुण्यकीर्तिरणामयः मनोजवतीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमना हविः सद्गति सत्कृति सत्ता सद्भूति सत्परायणः शूरसेन यदश्रेष्ठ सन्निवासुयामः भूतावासो वासुदेव सर्वासु निलयो नरः दर्पः दर्पदो दृप्तो दुर्धरोऽथापराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिर्मूर्तिमान् अनेकमूर्तिरव्यक्तशतमूर्तिसदानः एकोनैकसवक्किं यत्तत्पदमुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गचन्दनाङ्गरे धीरः विषमशून्यो धृताशिरशरश्वरः अमानी मानदो मान्यो लोकस्वामी त्रिलोकदुर सुमेधा मेधयो धन्य सत्यमेधाधराधरः तेजोरशोदितः सर्वशस्त्रधुरावरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाधरः चतुर्मूर्ति चतुर्बाहु चतुर्युग चतुर्गतिः चतुरात्मा चतुर्भाव चतुर्वेद विवेकपाद समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरार्यः शुभाङ्गो लोकसारङ्गसुनन्तु तन्तुवर्णः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भव सुन्दर सुन्दो रत्ननाभ सुलोचनः अर्को वाजसनशृङ्गी जयन्तः सर्वविजये सुवर्णबिन्दुरक्षोभ्य सर्ववागीश्वरेश्वरः महारुदो महागर्तो महाभूतो महागिरिः कुमुदकुन्दर कुन्द पर्जन्य पावनो विलः अमृतांशो मृतवपुः सर्वज्ञ सर्वतोमुखः सुलभः सुव्रतसिद्धशत्रुशत्रुतावणः न्यग्रोधोदुम्बरोऽश्वत्थश्चाणूरानशोणः सहस्रादि सप्तजीव सप्तैधा सप्तवाहनः अमूर्तिर्नगोचिन्त्यो भयकृद्भयनाशनः अनिर्वृत्स्थूलो गुणगुणनिर्गुणो महान् अद्रुतस्वद्रुतस्वास्य प्राग्वंशो वंशवर्णः भारवृत्तहितो योगी योगीश सर्वकामः आश्रमश्रमणक्षामसुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डोदमयितानमः अपराजित सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्य सत्यधर्मपरायणः अभिप्राय व्याघोरव्यवृत्तिवर्णः विहाय सकलज्योतिर्धृतिरुतमो विभुः रविर्विरोचनः सूर्य सविता रविलोचनः अनन्तो भोक्ता सुगतो नैकयोगजः अनिर्विण्ण सदामर्षि लोकाधिष्ठानमधुरः सनातनातनतमः कपिल कपिलव्ययः स्वस्ति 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 दक्षिणः हरौदकुण्डली चक्रे विक्रव्योजितजानः शब्दादिक शब्दसः शिशिर शर्वनेकरः अक्रूरपेशरो दक्षो दक्षिणः शनिनावरः विद्वत्तमो गीतभय पुण्यश्रवणकीर्तनः उत्तारणो दुःश्रुतिः पुण्यो स्वप्ननाशनः वीरः रक्षणसन्तो जीवनपर्यवसितः अनन्तरूपोऽनन्तश्रीमन्युर्भयावः चतुरस्रो गभीरात्मा विदिशो व्यादिशो विदः अनादिर्गुर्वो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधार्मिर्योधाता पुष्पः सतजागरः पूर्वरसत्पदाचार प्राणप्रणवप्रणः प्रमाणं प्राणनिलय प्राणभृत्प्राणजीवनः। सत्त्वं तत्त्वविवेकात्मा जन्म मृत्युजरादिकः पूर्वस्वसरुस्तारसपिता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृद्यज्ञकृद्यज्ञी यज्ञभृद्यज्ञसाधनः यज्ञान्तकृद्यज्ञगुह्य मन्नमन्नादैव च आत्मयोनि स्वयं जातो वैखानस्सामगायनः देवकीनन्दन श्रेष्ठा स्थिती च पापनाशनः शङ्खभृन्नन्दकी चक्री शारङ्घन्वागदाधः तथाङ्गपाणिरक्षोभ्य सर्वप्रहरणायुधः सर्वप्रहरणायुध ॐ नमैते। ॐ सहना भवतु सहनो भुनक्तु सह वीर्यं कर्वावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। श्री सच्चिदानंद सद्गुरु साईनाथ महाराज की जय। हरि ओम। श्रीशते लक्ष्मीश पत्न्यावहो रात्रे पार्श्वे नक्षत्राणि व्यात्तं कृष्णन्निखानहमुं मयिखान सर्वलोकं मयिखान। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। भूर्भुवस्वा सद्गुरु साईनाथ देवताभ्यो नमः। सकलोपचारार्थे गन्धाक्षतपुष्पैः सम्पूज्य अथ धूपः। वनस्पतिरसोद्भूतो गन्धाढ्यो गन्ध उत्तमः आघ्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यताम्। धूपमाघ्रापयामि दीपं दर्शयामि। चन्द्रमा मनसो जातश्चक्षोः सुवर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत। सद्गुरु साईनाथ देवताभ्यो नमः। दीपं समर्पयामि। दीपानान्तरनैवेद्यार्थे उपहारनैवेद्यं निवेदयामि। चतुरस्रमण्डलं कृत्वा धेनुमुद्रां प्रदर्शयेत्। गायत्री मन्त्राणि पात्राणि प्रोक्षयेत्। नैवेद्यं निवेदयामि। ॐ प्राणाय स्वाहा, ॐ अपानाय स्वाहा, ॐ व्यानाय स्वाहा, ॐ उदानाय।